शास्त्रोक्त विधि पूर्वक रुद्र पूजन के पश्चात रुद्राभिषेक किया जाता है। रुद्राभिषेक वेद मंत्रों से मंडित शिव आराधना का विशेष आयोजन है। शिव के सहस्राधिक रूपों एवं नामों के उल्लेख के साथ रुद्राभिषेक किया जाता है। वैसे रुद्राभिषेक में सभी देवताओं की स्तुति का समावेश होता है तथा ये देवाधिदेव महादेव सहित सभी देवताओं को समर्पित होता है। विधिपूर्वक रुद्राभिषेक करने से बड़े संकट से मुक्ति मिलती है तथा रोग, शोक, हानि तथा राज्य भय का अंत होता है। रुद्राभिषेक मंत्र 8 अध्यायों में विभाजित है, जिसके अंत में सुख शांति की प्राप्ति हेतु स्वस्ति वाचन तथा शांति पाठ किया जाता है। रुद्राभिषेक शिव आराधना का सबसे महत्वपूर्ण पूजन विधान है। ओम त्र्यंबकं हृदयाय नमः। ओम यजामहे शिरसे स्वाहा। ओम सुगंधिं पुष्टिवर्धनं शिखाय वौषधम्। ओम उर्वारुकमिव धनात् कवचाय हों। ओम मृत्योर्मुक्षीय नेत्रत्रयाय वौषधम्। ओम अमृतास्त्राय फट्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसम् रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवराभीतिहस्तं प्रसन्नं पद्मासीनं समन्ताद् स्तुतममरगणैः व्याघ्रकृत्तिं वसानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम्। हरि ओम गणानां त्वा गणपतिगो हवामहे प्रियाणां त्वा प्रियपतिगो हवामहे निधीनां त्वा निधिपतिगो हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधमा गायत्रे तृष्टुः जगद्यनुष्टुः बृहत्युष्णिहा ककुप्सोचेभिः सम्यन्तु त्वा द्विपदाजाश्चतुष्पदास्त्रिपदाजाश्च षट्पदाः द्विच्छन्दाजाश्च सच्छन्दाः शोचेभिः सम्यन्तु त्वा सहस्तोमाः सह छन्दस आवृताः सह भ्रमारेखयाः सप्तदैव्याः पूर्वे कां पन्थामनुदस्य धीरा अन्वादेभिरेरथ्यो नरस्मिन् यज्जाग्रतो दोरमुदैति दैवं तदो शुक्रस्य तथैवैति दूरङ्गमं ज्योतिखां ज्योतिरे कन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीखिनो यज्ञे गृह्णन्ति विदधे खुधीराः यदपूर्वं यक्षवन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्र ज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरवृतं प्रजासु यस्मान्नरते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यत्र ज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरभृतं प्रजासु यस्मान्नरते किञ्चन। किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन् ऋचाः सामयजो गुखितस्मिन् प्रतिष्ठितारथनाभ विमाराः यस्मिंश्चिदग्भो सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। सुखारतिरस्मानि भजन्मनुख्यान्ये नेयते भिर्वाजिन इव रक्ततिष्ठं जदधिरं जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ॐ सहस्रशेरका पुरुषः सहस्राक्षः सहस्रपाद स भूमिको सर्वतस्पृतवात्यतिष्ठद्दशाङ्गुदम् पुरुष एवेदग्गो सर्वं यद्भूतं यच्च भाव्यम् उतामृतवस्येशानो जदन्येनाधिरोहति एतावानस्य महिमातो ध्यायांश्च पुरुषः पादो स विश्वाभूतानि त्रिपादस्यामृतं देवे त्रिपादोर्ध्व उदयत्पुरुषः पादोऽस्येह भवत्पुनः ततो विखवन् व्यग्रामत्साशना रचने अभि ततो विराडजायत।